ॐ कवचम् राघवेन्द्रस्य यतीन्द्रस्य महात्मनः वक्ष्यामि गुरुवर्यस्य वाञ्छितार्थप्रदायकम् ऋषिरस्याप्पणाचार्यश्छन्दोरुष्टुप्रकीर्तितम् देवता श्रीराघवेन्द्र गुरुरिष्टार्थसिद्धये अष्टोत्तरशतम् जप्यम् भक्तियुक्तेन चेतसा उद्यत्प्रद्योतनद्योत धर्मकूर्मासने स्थितम् एद्यखद्योतनद्योत प्रतापम् राममानसम् धृतकाषायवसनम् तुलसीहारवक्षसम् दोर्दण्डविलसद्दण्डकमण्डलुविराजितम् अभयज्ञानमुद्राक्षमालाशीलकराम्बुजम् योगीन्द्रवन्द्यपादाब्जम् राघवेन्द्र गुरुम् भजे शिरो रक्षतु मे नित्यम् राघवेन्द्रोऽखिलेष्टदः पापाद्रिपाटने वज्रः केशान् रक्षतु मे सदा क्षमासुरगणाधीशो मुखम् रक्षतु मे गुरुः हरिसेवालब्ध सर्वसम्पत्फालम् ममावतु देवस्वभावोऽवतु मे दृशौ तत्त्वप्रदर्शकः इष्टप्रदाने कल्पद्रुश्रोत्रे श्रुत्यर्थबोधकः भव्यस्वरूपो मे नासान् जिह्वाम् मेवतु भव्यकृते आस्यम् रक्षतु मे दुःखतूलसङ्घाग्निचर्यकः सुखधैर्यादिसुगुणो भ्रुवौ मम सदावतु ओष्ठौ रक्षतु मे सर्वग्रहनिग्रहशक्तिमान् उपप्लवो दधेः सेतुर्दन्तान् रक्षतु मे सदा निरस्तदोषो मे पातु कपोलौ सर्वपालकः निरवद्यमहावेशः कण्ठम् मेवतु सर्वदा कर्णमूले तु प्रत्यर्थिमूकद्वकरवाङ्मम बहुवादिजयी पातु हस्तौ सत्तत्त्ववादकृत् करौ रक्षतु मे विद्वत्परिज्ञेयविशेषवान् वाग्वैखरी भव्यशेषजयी वक्षस्थलम् मम सती सन्तानसम्पत्तिभक्तिज्ञानादिवृद्धिकृते स्तनौ रक्षतु मे नित्यम् शरीरावद्यहानिकृते पुण्यवर्धनपादाब्जाभिषेकजलसञ्चयः नाभिम् रक्षतु मे पार्श्वौ द्युनदीतुल्यसद्गुणः पृष्ठम् रक्षतु मे नित्यम् तापत्रयविनाशकृते कटिम् मे रक्षतु सदा वन्ध्या सत्पुत्रदायकः जघनम् मेवतु सदा व्यङ्गस्वङ्गसमृद्धिकृते गुह्यम् रक्षतु मे पापग्रहारिष्टविनाशकृते भक्ताघविध्वंसकरनिजमूर्तिप्रदर्शकः मूर्तिमान् पातु मे रोमम् राघवेन्द्रो जगद्गुरुः सर्वतन्त्रस्वतन्त्रोऽसौ जानुनी मे सदावतु जङ्घे रक्षतु मे नित्यम् श्रीमध्वमतवर्धनः विजयीन्द्रकराब्जोत्थसुधीन्द्रवरपुत्रकः गुल्फौ श्रीराघवेन्द्रो मे यतिराट् सर्वदावतु पादौ रक्षतु मे सर्वभयहारी कृपानिधिः ज्ञानभक्तिसुपुत्रागुर्यशः श्रीपुण्यवर्धनः करपादाङ्गुलीः सर्वा ममावतु जगद्गुरुः प्रतिवादिजगस्वान्तभेदचिह्नादरो गुरुः नखानवतु मे सर्वान् सर्वशास्त्रविशारदः अपरोक्षीकृतः श्रीशः प्राच्यान् दिशि सदावतु सदक्षिणे चावतु माम् समुपेक्षितभावजः अपेक्षितप्रदाता च प्रतीच्यामवतु प्रभुः दजादाक्षिण्यवैराग्यवाक्पाटवमुखाङ्कितः सदोदीच्यामवतु माम् शापानुग्रहशक्तिमान् निखिलेन्द्रियदोषघ्नो महानुग्रहकृद्गुरुः
अधश्चोर्ध्वम् चावतु मामष्टाक्षरमनूदितम् आत्मात्मीयाघराशिघ्नो माम् रक्षतु विदिक्षु च चतुर्णाम् च पुमर्थानाम् दाता प्रातः सदावतु सङ्गमेवतु माम् नित्यम् तत्त्ववित्सर्वसौख्यकृते मध्याह्ने गम्य महिमा माम् रक्षतु महायशाः मृतपोतप्राणदाता सायाह्ने माम् सदावतु वेदिस्थपुरुषोज्जीवी निशीथे पातु माम् गुरुः वह्निस्थमालिकोद्धर्ता वह्नितापात् सदावतु समग्रटीका व्याख्याता गुरुर्मे विषयेवतु कान्तारेवतु माम् नित्यम् भाट्टसङ्ग्रहकृद्गुरुः सुधापरिमळोद्धर्ता स्वच्छन्दस्तु सदावतु राजचोरविषव्याधिजातो वन्यमृगादिभिः अपस्मारापहर्ता नः शास्त्रवित्सर्वदावतु गतौ सर्वत्र माम् पातूपनिषदर्थकृद्गुरुः ऋग्व्याख्यानकृदाचार्यस्थितौ रक्षतु माम् सदा मन्त्रालयनिवासी माम् जाग्रत्काले सदावतु न्यायमुक्तावलीकर्ता स्वप्ने रक्षतु माम् सदा माम् पातु चन्द्रिका व्याख्याकर्ता सुप्तौ हि तत्त्वकृते सुतन्त्रदीपिकाकर्ता मुक्तौ रक्षतु माम् गुरुः गीतार्थसङ्ग्रहकरः सदा रक्षतु माम् गुरुः श्रीमध्वमतदुग्धाब्धिचन्द्रो भतु सदा नघः इति श्रीराघवेन्द्रस्य कवचम् पापनाशनम् सर्वव्याधिहरम् सद्यः पावनम् पुण्यवर्धनम् य इदम् पठते नित्यम् निगमेन समाहितः अदृष्टिः पूर्णदृष्टिः स्यादेडमूकोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृते पीत्वा वारिनरोजेन कवचेनाभिमन्त्रितम् जहाति कुक्षिगान् रोगान् गुरुवर्यप्रसादतः प्रदक्षिणनमस्कारान् गुरोर्बृन्दावनस्य यः करोति परया भक्त्या तदेतत्कवचम् पठन् पङ्गुः कूणिश्च पौगण्डः पूर्णाङ्गो जायते ध्रुवम् शेषाश्च कुष्ठपूर्वाश्च नश्यन्त्यामयराशयः अष्टाक्षरेण मन्त्रेण स्तोत्रेण कवचेन च वृन्दावने सन्निहितमभिषिच्य यथाविधि यन्त्रे मन्त्राक्षराण्यष्टौ विलिख्यात्र प्रतिष्ठितम् षोडशैरुपचारैश्च सम्पूज्य त्रिजगद्गुरुम् अष्टोत्तरशताख्याभिरर्चयेत् कुसुमादिभिः फलैश्च विविधैरेव गुरोरर्चाम् प्रकुर्वतः नामश्रवणमात्रेण गुरुवर्यप्रसादतः भूतप्रेतपिशाचाद्यार्विद्रवन्ति दिशो दश पठेदेतत्त्रिकम् नित्यम् गुरोर्बृन्दावनान्तिके दीपम् संयोज्य विद्यावान् सभासु विजयी भवेत् राजचोरमहाव्याघ्रसर्पनक्रादिपीडनात् कवचस्य प्रभावेण भयम् तस्य न जायते सोमसूर्योपरागादिकाले बृन्दावनान्तिके कवचादित्रिकम् पुण्यमप्पणाचार्यदर्शितम् जपेद्यः स धनम् पुत्रान् भार्याम् च सुमनोरमाम् ज्ञानम् भक्तिम् च वैराग्यम् भुक्तिम् मुक्तिम् च शाश्वतीम् सम्प्राप्य मोदते नित्यम् गुरुवर्यप्रसादतः इति श्रीमदप्पणाचार्यविरचित श्रीराघवेन्द्रकवचम्।